ओम श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते परस्मैपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे सर्वादौ तावत् ग्रन्थकारेण भ्वादिगणे पठितं सूत्रं स्मारितं शेषात् कर्तरि परस्मैपदम् इति। तस्य एकम् उदाहरणमपि प्रदत्तमत्र अत्ति इति। ततः अग्रे अनुपराभ्यां क्रियः इति सूत्रं पठितं। कर्तृगेऽपि फले गन्धनादौ च परस्मैपदार्थम् इदं सूत्रं भवति इत्युक्तम्। अनुकरोति पराकरोति अपि च कर्तरि एव लकारः यत्र तत्रैव परस्मैपदविधानं न तु भावकर्मणोः इत्येतदर्थं कर्तरि इति अनुवृत्तिः अत्र स्वीक्रियते। अपि च तत्र उक्तं न चैवमपि कर्मकर्तरिपरसङ्गः, विवक्षया यत्र कर्म एव कर्ता सम्पद्यते तादृशकर्मकर्तरि अपि अयम् आत्मनेपदविधिः भवति, क्षन्तव्यम्, अयं परस्मैपदविधिः भवति इति न शङ्कनीयं कर्मणि। तत्र व्याख्यायाम् अस्माभिः अनुक्रियशब्दस्वयमेव इति पठितमेव सम्यक्। ततः कार्यातिदेशपक्षस्य मुख्यतया तत्र कर्मपदकर्मणातुल्यक्रियः इति आत्मनेपदस्य परेण अस्य बाधात् इति कार्यातिदेशपक्षमाश्रित्य कर्मपदकर्मणा इति भावकर्मणोः इति पूर्वं विद्यमानं शास्त्रमपि परत्वेन प्रकृते प्रापयति कार्यातिदेशपक्षम् आश्रित्य। शास्त्रादिदेशपक्षे अपि तत्र समन्वयनं कृतं। किं शास्त्रादिदेशपक्षे तु कर्तरिकर्मव्यतिहारे इत्यतः शेषात् कर्तरिपरस्मैपदम् इत्यतः च कर्तृग्रहणद्वयमनुवर्त्य कर्तैव यः कर्ता न तु कर्मकर्ता तत्र अनुपराभ्यां क्रियः इत्यनेन परस्मैपदम् इति व्याख्येयम् इति तत्र अस्माभिः पठितम्। एवं खलु। तदनन्तरं अभिप्रत्यतिभ्यः क्षिपः इति सूत्रम् अस्माभिः पठितं। नाम अभ्यादयः ये पठिताः वर्तन्ते तेभ्यः परतः क्षिपधातुः यदि तर्हि तस्मात् परतः परस्मैपदप्रत्ययः भवति इति। अतः तत्र अयं धातुः स्वरितेत् भवति इत्युक्तम्। अभिक्षिपति, प्रतिक्षिपति, अतिक्षिपति इत्यादीनि सर्वाणि अपि उदाहरणानि सर्वेषु लकारेषु अस्माभिः सूक्तानि। ततः अग्रिमं सूत्रम् अस्माभिः पठितं प्राद्वहः इति। प्रपूर्वाद् वहेः परस्मैपदं भवति प्रवहति इति सूत्रं साध्यते। प्रवहति इति उदाहरणम् अस्माभिः साधितं। ततः परेर्मृषः इति सूत्रं पठितं। परि एतस्मात् परतः मृषति धातोः परस्मैपदविधानं भवति परिमृश्यति खलु। भौवादिकस्य तु परिमर्शति इति भवत्येव। अतः चौरादिकः यः मृषधातुः तस्य निजभावपक्षे अपि परिमर्शति इत्येव रूपं भवति इत्युक्तं। व्याख्यायां विशेषः अयन् उक्तः। एतावत् विशेषः प्रवृत्तः गते पाठे। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन् परिमृश्यति इति,
चौरादिकस्यापि आधृषाद्वा इति निजभावे स्वरितेत्वेऽपि परस्मैपदमेव परिमर्शतीति भौवादिकस्य त्विति मृषु सहने सेचने च इति भौवादिकस्य तु परस्मैपदित्वात् परिमर्शतीत्येव रूपं सिद्धम्। अतोऽस्मिन् सूत्रे तस्य न ग्रहणमिति भावः इहेति। परेरिति योगो विभज्यते वः इत्यनुवर्तते। परेर्वः परस्मैपदमित्यर्थः परिवहति मृषति योगान्तरं तत्र परेः इत्यनुवर्तते। परेः मृषः परस्मैपदमिति उक्तः अर्थः इति केचिदाहुः इत्यर्थः। भाष्ये त्वयं योगविभागो न दृश्यते इति। एतावान् भागः अस्माकं व्याख्याभागः अस्माभिः गते पाठे पठितः। आहत्य एतावान् विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे प्रथमः पाठः परस्मैपदप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे परस्मैपदप्रकरणस्यास्य द्वितीयः पाठः आरब्धो भवति। समीचीनम्। तत्र सूत्रम् अग्रिमं पठनीयं वर्तते। व्याङ्परिभ्यो रमः। व्याख्यायामपि समग्रं सूत्रं पठितं वर्तते। तत्र रमु क्रीडार्थकः अयं धातुः आत्मनेपदी अस्माभिः भ्वादिगणे पठितः अनिट् च। प्रकृते तु व्याङ्परिभ्यः पञ्चम्यन्तं पदं भवति। रमः इति पञ्चम्यन्तं भवति। विश्च आङ्च परिश्च व्याङ्परयः तेभ्यः व्याङ्परिभ्यः एवम् इतरेतरयोगद्वन्द्वः भवति। शेषात् करदरिपरस्मैपदमित्यतः परस्मैपदित्यनुवर्तते। अतः सूत्रार्थः स्पष्टः एव यत् व्यादिभ्यः परतः रन्धातोः परस्मैपदं भवति, आत्मनेपदं न भवति। तदेव व्याख्याता कथयति रमेरनुदात्तेत्वाद्विधिरयम्। नाम रमधातुः अनुदात्तेतः खलु अनुदात्तेत् खलु भवति। अतः अनुदात्तङ्गित आत्मनेपदम् इत्यतः इत्यनेन आत्मनेपदविधानं तत्र भवति। आत्मनेपदविधानं यदि स्यात् तर्हि तु तत्र विरमते इत्यादीनि रूपाणि स्युः। परन्तु एषु उपसर्गेषु तु रमधातोः परस्मैपदमेव अपेक्षितमित्यतः एतत् सूत्रारम्भः। सम्यक्। रूपाणि वदामः। मूले विरमति इति एकं रूपं दत्तमस्ति। अन्यानि रूपाणि वदामः। तत्र लटि विरमति विरमतः विरमन्ति विरमसि विरमथः विरमथः विरमामि विरमावः विरमामः। लिटि विरराम विररेमतुः विररेमुः विररेमिथ विररेमथुः विररेम विररेम विरराम विररम विररेमिव विररेमिम। लुटि विरन्ता विरन्तारौ विरन्तारः अनिट् खलु धातुः। विरन्ता विरन्तारौ विरन्तारः विरन्तासि विरन्तास्थः विरन्तास्थ विरन्तास्मि विरन्तास्वः विरन्तास्मः। ततः लुटि विरंस्यति विरंस्यतः विरंस्यन्ति लुटि जातानि खलु लृटि विरंस्यति विरंस्यतः विरंस्यन्ति विरंस्यसि विरंस्यत्थः विरंस्यथः विरंस्यामि विरंस्यावः विरंस्यामः। लोटि विरमतु विरमतात् विरमतां विरमन्तु विरम विरमतात् विरमतं विरमत विरमाणि विरमाव विरमाम। लङि व्यरमत् व्यरमतां व्यरमन् व्यरमः व्यरमतं व्यरमत व्यरमं व्यरमाव विरमाम। विधिलिङि विरमेत् विरमेतां विरमेयुः विरमेः विरमेतं विरमेत विरमेयं विरमेव विरमेम। आश्रितिङि विरम्यात् विरम्यास्तां विरम्यासुः विरम्याः विरम्यास्तं विरम्यास्त विरम्यासं विरम्यास्व विरम्यास्म। लुङि व्यरंसीत् व्यरंसिष्टां व्यरंसिषुः व्यरंसीः व्यरंसिष्ठां व्यरंसिष्टं व्यरंसिष्ट व्यरंसिषं व्यरंसिष्व व्यरंसिष्म। एवं खलु। ततः लुङि लृङि
व्यरंस्यत् व्यरंस्यतां व्यरंस्यन् व्यरंस्यः व्यरंस्यतं व्यरंस्यत व्यरंस्यं व्यरंस्याव व्यरंस्याम इति इमानि रूपाणि भवन्ति। व्याख्याता कथयति आरमति परिरमति इत्यप्युदाहार्यं। यतोहि आङ् अपि अस्ति परि इत्यपि अस्ति, अतः रूपाणि वदामः। लटि आरमति आरमतः आरमन्ति आरमसि आरमथः आरमथ आरमामि आरमावः आरमामः। लिटि आरराम आररेमतुः आरराम आरेमतुः आरेमुः आरेमिथ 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 आरेमथुः आरेम आरराम आररम आरेमिव आरेरिम। लुटि आरन्ता आरन्तारो आरन्तारः आरन्तासे आरन्तासि आरन्तास्थः आरन्तास्थः आरन्तास्मि आरन्तास्वः आरन्तास्मः। लृटि आरंस्यति आरंस्यतः आरंस्यन्ति आरंस्यसि आरंस्यत्थः आरंस्यथः आरंस्यामि आरंस्यावः आरंस्यामः। लोटि आरमतु आरमतात् आरमताम् आरमन्तु आरम आरमतात् आरमतम् आरमत आरमाणि आरमाव आरमाम। लङि आरमत् आरमताम् आरमन् आरमः आरमतम् आरमत आरमम् आरमाव आरमाम। विधिनि आरमेत आरमेताम् आरमेयुः आरमेः आरमेतम् आरमेत आरमेयम् आरमेव आरमेम। आशिलिङि आरम्यात् आरम्यास्ताम् आरम्यासुः आरम्याः आरम्यास्तम् आरम्यास्त आरम्यासम् आरम्यास्व आरम्यास्म। लुङि आरंसीत् आरंसिष्टान् आरंसिषुः आरंसीः आरंसिष्टम् आरंसिष्ट आरंसिषम् आरंसिष्व आरंसिष्म। लृङि आरंस्यत् आरंस्यताम् आरंस्यन् आरंस्यः आरंस्यतम् आरंस्यत आरंस्यम् आरंस्याव आरंस्याम। सम्यक्। ततः अग्रे परि उपसर्गपूर्वकतया अपि रूपाणि वदामः। परिरमति मूले व्याख्यातरा दत्तं खलु, अतः वदामि। परिरमति परिरमतः परिरमन्ति परिरमसि परिरमत्थः परिरमथः परिरमामि परिरमावः परिरमामः। लिटि परिरमाम परिरेमतुः परिरेमुः परिरेमिथ परिरेमथुः परिरेम परिरेम परिरमाम परिररम परिरराम परिररम परिरेमिव परिरेमिम। लुटि परिरन्ता परिरन्तारो परिरन्तारः परिरन्तासि परिरन्तास्थः परिरन्तास्थः परिरन्तास्मि परिरन्तास्वः परिरन्तास्मः। लृटि परिरंस्यति परिरंस्यतः परिरंस्यन्ति परिरंस्यसि परिरंस्यत्थः परिरंस्यतः परिरंस्यामि परिरंस्यावः परिरंस्यामः। लोटि परिरमतु परिरमतात् परिरमताम् परिरमन्तु परिरम परिरमतात् परिरमत परिरमतं परिरमत परिरमाणि परिरमाव परिरमाम। लुङि पर्यरमत् पर्यरमतां पर्यरमन् पर्यरमः पर्यरमतं पर्यरमत पर्यरमं पर्यरमाव परिरमाम। विधिलिङि परिरमेत् परिरमेतां परिरमेयुः परिरमेः परिरमेतं परिरमेत परिरमेयं परिरमेव परिरमेम। आशिलिङि परिरम्यात् परिरम्यास्तां परिरम्यासुः परिरम्याः परिरम्यास्तं परिरम्यास्त परिरम्यासं परिरम्यास्व परिरम्यास्म। लुङि पर्यरंसीत् पर्यरंसिष्टां पर्यरंसिषुः पर्यरंसीः पर्यरंसिष्टं पर्यरंसिष्ट पर्यरंसिषं पर्यरंसिष्व पर्यरंसिष्म। ततः लृङि पर्यरंस्यत् पर्यरंस्यतां पर्यरंस्यन् पर्यरंस्यः पर्यरंस्यतं पर्यरंस्यत पर्यरंस्यं पर्यरंस्यं पर्यरंस्याव पर्यरंस्याम इति इमानि अत्र रूपाणि भवन्ति। एतावानश्च विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। उपाच्च इत्यस्ति। उपात् इति पञ्चम्यन्तं च इति अव्ययपदं भवति। शेषात् कर्तृपरस्मैपदमित्यतः परस्मैपदमित्यनुवर्तते। सूत्रार्थं व्याख्याता कथयति उपपूर्वादपि रमेः परस्मैपदम्
इत्यर्थः। गतसूत्रात् रम् इत्यपि अनुवर्तते इति भावः। सम्यक्। व्याख्याता कथयति उत्तरसूत्रे उपादित्यस्यैव अनुवृत्तये व्याङ्पर्युपेभ्यः रमेः इति नोक्तम्, अतः सूत्रं पृथक् कृतमिति भावः। अत्र विरमति इत्यर्थे उपरमतीति नोदाहरणं तस्य अकर्मकतया उत्तरसूत्रे परस्मैपदविकल्पविधानात्। सम्यक्। अतः उपरमति इत्येतस्य भिन्नः अर्थः कथयति। अतः सकर्मकम् उदाहरति यज्ञदत्तम् उपरमतीति। एवं खलु कथयति। ननु विरामार्थकत्वात् कथं सकर्मकता इत्यतः आह उपरमयति इत्यर्थः। किमुक्तं मूले न व्याख्यातरा किमुक्तम् अत्र विरमति नाम पूर्वम् अत्र विरमति इत्यर्थे उपरमति इति नोदाहरणं तस्य अकर्मकतया उत्तरसूत्रेण परस्मैपदविकल्पनात् एवं नाम विभाषाकर्मकात् इत्यनेन वक्ष्यते। अतः सकर्मकम् उदाहरति यज्ञदत्तम् उपरमति कथयति। सम्यक् अग्रे कथयति। ननु विरामार्थकत्वात् कथं सकर्मकता इत्यतः आह उपरमयति इत्यर्थ इति। एवं खलु नाम यज्ञम् उपरमति इत्येतस्य अर्थः उपरमयति इति कथयति। ननु निजभावात् नाम उपरमयति इत्यत्र तु यः अर्थः उच्यते उपरमयति इति तत्र तु णिच् अस्ति खलु, परन्तु उपरमति इत्यत्र णिच् नास्ति खलु। अतः निजभावात् कथमत्र उपरमयति इत्यर्थः उच्यते इति कथयति। ननु निजभावात् कथमयमर्थो लभ्यते तथाः अन्तर्भावितरणर्थोऽयमिति। अन्तर्भावितरणर्थः अयं वर्तते। नाम अत्र ण्यर्थः यः वर्तते अन्तर्भावितः वर्तते। णिच् नास्ति तथापि ण्यर्थः तत्र वर्तते। कुतः एवमुच्यते? किमपि सूत्रं तथा वर्तते वा इति चेत् तथा न। कुतः? धातूनाम् अनेकार्थत्वादिभावः। धातूनाम् अनेकार्थत्वं प्रकृते वर्तते इति भावः। एवं खलु। अतः प्रकृते एवं संगतिः द्रष्टव्या। उपरमति इत्यादीन्यपि तर्हि उदाहरणानि वक्तव्यानि। उपरमति उपरमतः उपरमन्ति उपरमसि उपरमत्थः उपरमथ उपरमामि उपरमावः उपरमामः लिटि। उपरराम उपरेमतुः उपरेमुः उपरेमिथ उपरेमथुः उपरेमथ उपरराम उपररम उपरेमिव उपरेमिम लुटि। उपरन्ता उपरन्तारो उपरन्तारः उपरन्तासि उपरन्तास्थः उपरन्तास्थः उपरन्तास्मि उपरन्तास्वः उपरन्तास्मः लृटि। उपरंस्यति उपरंस्यतः उपरंस्यन्ति उपरंस्यसि उपरंस्यथः उपरंस्यथ उपरंस्यामि उपरंस्यावः उपरंस्यामः लोटि। उपरमतु उपरमतात् उपरमताम् उपरमन्तु उपरम उपरमतात् उपरमतम् उपरमत उपरमाणि उपरमाव उपरमाम लङि। उपारमत् उपारमताम् उपारमन् उपारमः उपारमतम् उपारमता उपारमम् उपरमाव उपरमाम विधिनि। उपरमेत् उपरमेताम् उपरमेयुः उपरमेः उपरमेतम् उपरमेत उपरमेयम् उपरमेव उपरमेम आशिलिङि। उपरम्यात् उपरम्यास्ताम् उपरम्यासुः उपरम्याः उपरम्यास्तम् उपरम्यास्त उपरम्यासम् उपरम्यास्व उपरम्यास्म लुङि। उपारंसीत् उपारंसिष्टाम् उपारंसिषुः उपारंसीः उपारंसिष्टम् उपारंसिष्ट उपारंसिषम् उपारंसिष्व उपारंसिष्म। ततः लृङि। उपारंस्यत् उपारंस्यताम् उपारंस्यन् उपारंस्यः उपारंस्यतम् उपारंस्यत उपारंस्यम् उपारंस्याव उपारंस्याम इति अत्र रूपाणि भवन्ति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं भवति विभाषाकर्मकात्। तत्र विभाषा इति प्रथमान्तं प्रथमं पदम्, अकर्मकात् इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तम्। उपाच्च इत्यतः उपात् इति अनुवर्तते।
शेषात् कर्तरिपरस्मैपदम् इत्यतः परस्मैपदमिति अनुवर्तते। तदेव व्याख्याता कृते उपादिति रम इति ओ व्याङ्परिभ्यो रमः इत्यतः रमः इत्यपि अनुवर्तते। परस्मैपदमिति च अनुवर्तते। तदाह उपाद्रमेरिति सूत्रार्थः द्रष्टव्यः मूले। उपाद्रमेः अकर्मकात् परस्मैपदं वा उपपुजरपूर्वकात् रमधातुः अकर्मकश्चेत् तर्हि तस्मात् परतः विकल्पेन परस्मैपदत्वं भवति इति भावः। नाम पक्षे आत्मनेपदविधानमपि भवति इति भावः। उदाहरति उपरमति उपरमते वा निवर्तते इत्यर्थः। एवं खलु निवृत्तिं प्राप्नोति अथवा निवृत्ति भवति इति भावः। तत्र उपरमति इत्यादीनि रूपाणि तु सद्य एव उक्तानि। उपरमते इत्यादीन्यपि रूपाणि वदामः। तत्र लटि उपरमते उपरमेते उपरमन्ते उपरमसे उपरमेथे उपरमध्वे उपरमे उपरमावहे उपरमामहे लिटि उपरेमे उपरेमाते उपरेमिरे उपरेमिषे उपरेमाथे उपरेमिध्वे उपरेमे उपरेमिवहे उपरेमिमहे लुटि उपरन्ता उपरन्तारौ उपरन्तारः उपरन्तासे उपरन्तासाथे उपरन्ताध्वे उपरन्ताहे उपरन्तास्वहे उपरन्तास्महे लृटि उपरंस्यते उपरंस्येते उपरंस्यन्ते उपरंस्यसे उपरंस्येथे उपरंस्यध्वे उपरंस्ये उपरंस्यावहे उपरंस्यामहे लोटि उपरमताम् उपरमेताम् उपरमन्ताम् उपरमस्व उपरमेथाम् उपरमध्वम् उपरमयि उपरमावहै उपरमामहै लङि उपारमता उपारमेताम् उपारमन्ता उपारमथाः उपारमेथाम् उपारमध्वम् उपारमे उपारमावहि उपारमामहि विधिनि उपरमेता उपरमेयाताम् उपरमेरन् उपरमेथाः उपरमेयाथाम् उपरमेध्वम् उपरमेय उपरमेवहि उपरमेमहि आशिलिङि उपरंसीष्टा उपरंसीयास्ताम् उपरंसीरन् उपरंसीष्ठाः उपरंसीयास्थाम् उपरंसीढ्वम् उपरंसीया उपरंसीवहि उपरंसीमहि लुङि उपारंस्ता उपारंसाताम् उपारंसता उपारंस्थाः उपारंसाथाम् उपारन्ध्वम् उपारंसि उपारंस्वहि उपारंस्महि लृङि उपारंस्यता उपारंस्येताम् उपारंस्यन्ता उपारंस्यथाः उपारंस्येथाम् उपारंस्यध्वम् उपारंस्ये उपारंस्यावहि उपारंस्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। एतावांश्च विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति बोधयुध मूलं पश्यामश्चेत् बोधयुध नशजनेङ् पृद्रुसृभ्योणेः इत्यस्ति। तत्र बोधयुधनशजनेङ् पृद्रुसृभ्यः इति पञ्चम्यन्तं पञ्चमीविभक्तेः बहुवचनान्तं भवति। णेः इत्यपि पञ्चम्यन्तं भवति। बुधश्च युधश्च नशश्च जनश्च इञ्च पृश्च दृश्च सृश्च बुध युध नश जनेङ् पृद्रुसृभ्यः अष्टधातवः अत्र सन्ति खलु। बुध युध नश जन इङ् पृ दृ सृ एवम् अष्टधातवः सन्ति। एतेषाम् इतरेतर योगद्वन्द्वः अत्र भवति। शेषात् कर्तरिपरस्मैपदम् इत्यतः परस्मैपदम् इत्यनुवर्तते। व्याख्याता अपि द्वन्द्वं कथयन्नस्ति। बुधयुधनशजन इङ् पृद्रुसृ एषां द्वन्द्वः एवं खलु। परस्मैपदमित्यनुवर्तते णि इति प्रत्ययः अतः प्रत्ययग्रहणदन्ताः ग्राह्या इति परिभाषया ण्यन्तेभ्यः इति अर्थः लभ्यते। अतः सूत्रार्थः क्रियते मूले एभ्यः ण्यन्तेभ्यः परस्मैपदं स्यात् इति।
इत्युच्यते। अपि च उक्तं णिचश्च इत्यस्यापवादः। ण्यन्तात् कर्तृगामिनि क्रियाफलं चेत् आत्मनेपदं, परगामिनि क्रियाफलं चेत् परस्मैपदम् इति उच्यते खलु। परन्तु तथा न, अत्र तु कथञ्चित् वा फलं भवतु नाम परस्मैपदमेव। सम्यक्। बोधयति पद्मं प्रथमं धातुमादाय वदति बुधधातुमादाय। णन्तात् लघुपदगुणे च सति बोधि इति भवति, लटिति पिशपि बोधयति इति धातुः तत्र भवति। एवं खलु। अतः अत्र बोधयति इति परस्मैपदविधानमेव एतेन नाम परस्मैपदानमेव भवति इति एतेन सूत्रेण अत्र क्रियते। परस्मैपदविधानम् इति भावः। बोधयति पद्मं सूर्येति शेषः। सूर्यः पद्मं बोधयति। कथयति बुद्धिर्विकसनार्थः। विकसनार्थपरः अत्र बुधधातुः वर्तते भावः। कथयति विकसति। पद्मम् अत्र पाठः लुप्तः वर्तते वस्तुतः। अत्र पद्मं स्यात् इति चिन्तयामि। भवतां सविधे यदि पाठः न लुप्तः तर्हि तु चिन्ता नास्ति। एवं खलु। विकसति पद्मं तद् विकासयति सूर्यः इत्यर्थः। एवं खलु। एवमत्र सङ्गतिः द्रष्टव्या। अस्तु। अग्रे कथयति व्याख्याता अणावकर्मकात् चित्तवत्कर्तृकात् इति परस्मैपदं तु न सिद्ध्यति अणौ पद्मस्य कर्तृतया चित्तवत् कर्तृकत्वाभावात्। नाम अणु अण्यन्तावस्थायां विकसति पद्मम् इत्यत्र पद्मस्य कर्तृतया नाम पद्मस्य कर्तृत्वं भवति चित्तवत् कर्तृकत्वा नाम चित्तवत् कर्तृकत्वं तस्य न भवति। पद्मनि चित्तं न भवति इति भावः। सजीवत्वं तु अस्ति, सचित्तत्वं नास्ति इति व्याख्यातुः अभिप्रायः। सम्यक्। तर्हि प्रकृते रूपाणि वदामः। तत्र लटि बोधयति बोधयतः बोधयन्ति बोधयसि बोधयत्थः बोधयथ बोधयामि बोधयावः बोधयामः। एवं खलु। ततः आम् लिटि क्रीडिटि बोधयाञ्चकार बोधयाञ्चक्रतुः बोधयाञ्चक्रुः बोधयाञ्चकर्थ बोधयाञ्चक्रतुः बोधयाञ्चक्र बोधयाञ्चकार बोधयाञ्चक्र बोधयाञ्चक्रिव बोधयाञ्चक्रिम भुविलिटि बोधयां बभूव बोधयां बभूवतुः बोधयां बभूवुः बोधयां बभूविथ बोधयां बभूवथुः बोधयां बभूव बोधयां बभूव बोधयां बभूविव बोधयां बभूविम असिलिटि बोधयामास बोधयामासतुः बोधयामासुः बोधयामासिथ बोधयामासतुः बोधयामास बोधयामास बोधयामासिव बोधयामासिम लुटि बोधयिता बोधयितारौ बोधयितारः बोधयितासि बोधयितास्थः बोधयितास्थ बोधयितास्मि बोधयितास्वः बोधयितास्मः लृटि बोधयिष्यति बोधयिष्यतः बोधयिष्यन्ति बोधयिष्यसि बोधयिष्यत्थः बोधयिष्यथ बोधयिष्यामि बोधयिष्यावः बोधयिष्यामः लोटि बोधयतु बोधयतात् बोधयतां बोधयन्तु बोधय बोधयतात् बोधयतं बोधयत बोधयानि बोधयाव बोधयाम लङि अबोधयत् अबोधयताम् अबोधयन् अबोधयः अबोधयतम् अबोधयत अबोधयम् अबोधयाव अबोधयाम विधिलिङि बोधयेत् बोधयेतां बोधयेयुः बोधयेः बोधयेतं बोधयेत बोधयेयं बोधयेव बोधयेम आशीर्लिङि
बोध्यात् बोध्यास्तां बोध्यासुः बोध्याः बोध्यास्तं बोध्यास्तबोध्यासं बोध्यास्व बोध्यास्म लुङि अबूबुधत् अबूबुधताम् अबूबुधन् अबूबुधः अबूबुधतम् अबूबुधत अबूबुधम् अबूबुधः व अबूबुधः लृङि अबोधयिष्यत् अबोधयिष्यताम् अबोधयिष्यन् अबोधयिष्यः अबोधयिष्यतम् अबोधयिष्यत अबोधयिष्यम् अबोधयिष्याव अबोधयिष्याम सम्यक् ततः युध इति अग्रिमः धातुः भवति तत्र उदाह्रियते योधयति काष्ठानि व्याख्याता कथयति काष्ठानि युध्यन्ते स्वयमेव तानि योधयतीत्यर्थः सम्यक् कथयति अणावचित्तवत् कर्तृकात् अणावचित्तवत् कर्तृकात् कथे अर्थात् विच्छिद्य वदामि अणौ अचित्तवत् कर्तृकात् अणावक्रमकात् चित्तवत् कर्तृकात् इति इत्यस्य न प्राप्तिः अतएव योधयति देवदत्तम् इति नोदाहृतम् अणौ अकर्मकात् चित्तवत् कर्तृकात् इत्येव सिद्धेः सम्यक् एवमग्रेपि ज्ञेयं नाम एतादृशमेव सूत्रस्य सार्थक्यम् अथवा अपेक्षा उत्तरोत्तर उदाहरणेष्वपि द्रष्टव्यः इति भावः एवं खलु तर्हि योधयति इत्यादीनि रूपाणि अपि वदामः लटि योधयति योधयतः योधयन्ति योधयसि योधयथः योधयथ योधयामि योधयावः योधयामः सम्यक् लिटि क्रीलिटि योधयाञ्चकार योधयाञ्चक्रतुः योधयाञ्चक्रुः योधयाञ्चकर्थ योधयाञ्चक्रतुः योधयाञ्चक्र योधयाञ्चकार योधयाञ्चकृव योधयाञ्चकृम क्रीलिटि भूलिटि योधयां बभूव योधयां बभूवतुः योधयां बभूवुः योधयां बभूविथ योधयां बभूवथुः योधयां बभूव योधयां बभूव योधयां बभूविव योधयां बभूविम ततः असिलिटि योधयामास योधयामासतुः योधयामासुः योधयामासिथ योधयामासथुः योधयामास योधयामास योधयामासिव योधयामासिम ततः लुटि योधयिता योधयितारौ योधयितारः योधयितासे योधयितासि योधयितास्थः योधयितास्थ योधयितास्मि योधयितास्वः योधयितास्मः लृटि योधयिष्यति योधयिष्यतः योधयिष्यन्ति योधयिष्यसि योधयिष्यत्थः योधयिष्यथ योधयिष्यामि योधयिष्यावः योधयिष्यामः लोटि योधयतु योधयतात योधयतां योधयन्तु योधय योधयतात योधयतं योधयत योधयानि योधयाव योधयामः लङि अयोधयत् अयोधयताम् अयोधयन् अयोधयः अयोधयतम् अयोधयत अयोधयम् अयोधयाव अयोधयाम विधिनि योधयेत् योधयेतां योधयेयुः योधयेः योधयेतं योधयेत योधयेयं योधयेव योधयेम आशीर्लिङि योध्यात् योध्यास्तां योध्यासुः योध्याः योध्यास्तं योध्यास्त योध्यासं योध्यास्व योध्यास्म लुङि तत्र अयुयुधत् अयुयुधताम् अयुयुधन् अयुयुधः अयुयुधतम् अयुयुधत अयुयुधम् अयुयुधाव अयुयुधाम लृङि अयोधयिष्यत् अयोधयिष्यताम् अयोधयिष्यन् अयोधयिष्यः अयोधयिष्यतम् अयोधयिष्यत अयोधयिष्यम् अयोधयिष्याव अयोधयिष्याम इति इमानि अत्र रूपाणि भवन्ति अग्रे नाशयति दुःखं नश इति धातुः अस्ति खलु अग्रे नाशयति दुःखं नश अदर्शने इति धातुः भवति खलु कति दुःखं नश्यति तद् नाशयति हरिः इत्यर्थः जनयति सुखम् अस्तु तद् जनधातुः विषये अग्रे वर्तते एवं खलु अतः आदौ प्रकृते णश इति धातोः
रूपाणि द्रष्टव्यानि स्युः। तत्र णश अदर्शने इत्येव खलु। तत्र लटि नाशयति नाशयतः नाशयन्ति नाशयसि नाशयत्थः नाशयथ नाशयामि नाशयावः नाशयामः लिटि तत्रापि क्रीलिटि। आम् नाशयाञ्चकार नाशयाञ्चक्रतुः नाशयाञ्चक्रुः नाशयाञ्चकर्थ नाशयाञ्चक्रतुः नाशयाञ्चक्र नाशयाञ्चकार नाशयाञ्चकर नाशयाञ्चकृव नाशयाञ्चकृम भूविलिटि नाशयां बभूव नाशयां बभूवतुः नाशयां बभूवुः नाशयां बभूविथ नाशयां बभूवथुः नाशयां बभूव नाशयां बभूव नाशयां बभूविव नाशयां बभूविम। ततः अग्रे असिलिटि नाशयामास नाशयामासतुः नाशयामासुः नाशयामासिथ नाशयामासतुः नाशयामास नाशयामास नाशयामासिव नाशयामासिम लुटि नाशयिता नाशयितारौ नाशयितारः नाशयितासि नाशयितास्थः नाशयितास्थ नाशयितास्मि नाशयितास्वः नाशयितास्मः लृटि नाशयिष्यति नाशयिष्यतः नाशयिष्यन्ति नाशयिष्यसि नाशयिष्यथः नाशयिष्यथ नाशयिष्यामि नाशयिष्यावः नाशयिष्यामः लोटि नाशयतु नाशयतात् नाशयतां नाशयन्तु नाशय नाशयतात् नाशयतं नाशयत नाशयानि नाशयाव नाशयाम लङि अनाशयत् अनाशयताम् अनाशयन् अनाशयः अनाशयतम् अनाशयत अनाशयम् अनाशयाव अनाशयाम इति नाशयेत् नाशयेतां नाशयेयुः नाशयेः नाशयेतं नाशयेत नाशयेयं नाशयेव नाशयेम आश्रिलिङि नाश्यात् नाश्यास्तान् नाश्यासुः नाश्याः नाश्यास्तं नाश्यास्त नाश्यासं नाश्यास्व नाश्यास्म लुङि अनीनशत् अनीनशताम् अनीनशन् अनीनशः अनीनशतम् अनीनशत अनीनशम् अनीनशाव अनीनशाम लृङि अनाशयिष्यत् अनाशयिष्यताम् अनाशयिष्यन् अनाशयिष्यः अनाशयिष्यतम् अनाशयिष्यत अनाशयिष्यम् अनाशयिष्याव अनाशयिष्याम। सम्यक् इमानि अत्र रूपाणि भवन्ति। अग्रे जनधातुः अस्ति तस्य उदाहरणं दीयते जनयति सुखं व्याख्याता कथयति जनयति सुखं कथयति जायते सुखं तद् जनयति हरिरित्यर्थः। ण्यन्तता कथम् अत्र तद् एवम् उदाहरण नाम वाक्यद्वयेन उदाहरणस्य अर्थः अत्र बोध्यमानः वर्तते इति भावः। समीचीनं। तत्र लटिपरस्मैपदे जनयति जनयतः जनयन्ति जनयसि जनयत्थः जनयथ जनयामि जनयावः जनयामः लिटि जनयाञ्चकार तत्र क्रीलिटि जनयाञ्चकार जनयाञ्चक्रतुः जनयाञ्चक्रुः जनयाञ्चकर्थ जनयाञ्चक्रतुः जनयाञ्चक्र जनयाञ्चकार जनयाञ्चक्र जनयाञ्चकृव जनयाञ्चकृम भुविलिटि जनयां बभूव जनयां बभूवतुः जनयां बभूवुः जनयां बभूविथ जनयां बभूवथुः जनयां बभूव जनयां बभूव जनयां बभूविव जनयां बभूविम लुटि असिलिटि जनयामास जनयामासतुः जनयामासुः जनयामासिथ जनयामासथुः जनयामास जनयामास जनयामासिव जनयामासिम लुटि जनयिता जनयितारौ जनयितारः जनयितासि जनयितास्तः जनयितास्थ जनयितास्मि जनयितास्वः जनयितास्मः लृटि जनयिष्यति जनयिष्यतः जनयिष्यन्ति जनयिष्यसि जनयिष्यत्थः जनयिष्यथ जनयिष्यामि जनयिष्यावः जनयिष्यामः। ततः जनयिष्यति एवं लृटि रूपाणि उक्तानि खलु लोटि जनयतु जनयतात् जनयतान् जनयन्तु जनय जनयतात् जनयतं जनयत जनयानि जनयाव जनयाम लङि अजनयत् अजनयताम् अजनयन् अजनयः अजनयतम् अजनयत अजनयम् अजनयाव अजनयाम विधिः जनयेत् जनयेतान् जनयेयुः जनयेः जनयेतं जनयेत जनयेयं जनयेव जनयेम आश्लिङि जन्यात् जन्यास्तान् जन्यासुः जन्याः जन्यास्तं जन्यास्त जन्यासं जन्यास्व जन्यास्म लुङि
अजनयिष्ट अजनयिषाताम् अजनयिषत अजनयिष्ठाः अजनयिषाथाम् अजनयिष्ठुम् अजनयिषि अजनयिष्वहि अजनयिष्महि क्षन्तव्यः अजीजनत् अजीजनताम् अजीजनन् अजीजनत अजीजनथाः अजीजना नैव अजीजनत् अजीजनताम् अजीजनन् अजीजनः अजीजनतम् अजीजनत अजीजनम् अजीजनाव अजीजनाव इति लुङि लृङि अजनिष्यत् अजनिष्यताम् अजनिष्यन् अजनिष्यः अजनिष्यतम् अजनिष्यत अजनिष्यम् अजनिष्याव अजनिष्याम सम्यक् ततः अग्रे इङ् धातोः सन्दर्भे विशेषः उच्यमानः वर्तते अस्यणन्तानि रूपाणि अस्माभिः अणिच् प्रकरणे अध्यापयति अध्यापयतः अध्यापयन्ति इत्यादीनि सूक्तानि एव सन्ति अतः पुनः नोच्यन्ते कथयति अधीते वेदं विधिः विधिः नाम ब्रह्म तमध्यापयति इत्यर्थः अस्तु रूपाणि तु उक्तानि सन्ति अग्रिमं धातुं पश्यामः प्रावयति प्रापयति इत्यर्थः प्रावयति इत्यस्य व्याख्याता कथयति पुरुगतौ इत्यस्य उदाहरति प्रावयति इति गत्यर्थकत्वम् इति मत्वा आह प्रापयति इत्यर्थः एवं खलु तर्हि अस्य रूपाणि वदामः तत्र लिटि प्रावयति प्रावयतः प्रावयन्ति प्रावयसि प्रावयथः प्रावयथः प्रावयामि प्रावयावः प्रावयामः लिटि क्रीलिटि प्रावयाञ्चकार प्रावयाञ्चक्रतुः प्रावयाञ्चक्रुः प्रावयाञ्चकर्थः प्रावयाञ्चक्रतुः प्रावयाञ्चक्र प्रावयाञ्चकार प्रावयाञ्चक्र प्रावयाञ्चकृभ प्रावयाञ्चकृम ततः अग्रे भुविलिटि प्रावयामास नैव प्रावयां बभूव प्रावयां बभूवतुः प्रावयां बभूवुः प्रावयां बभूविथ प्रावयां बभूवथुः प्रावयां बभूव प्रावयां बभूव प्रावयां बभूविव प्रावयां बभूविम लुटि प्रावयिता प्रावयितारो प्रावयितारः प्रावयितासि प्रावयितास्थः प्रावयितास्थः प्रावयितास्मि प्रावयितास्वः प्रावयितास्मः लृटि प्रावयिष्यति प्रावयिष्यतः प्रावयिष्यन्ति प्रावयिष्यसि प्रावयिष्यथः प्रावयिष्यथः प्रावयिष्यामि प्रावयिष्यावः प्रावयिष्यामः लोटि प्रावयतु प्रावयतात् प्रावयतां प्रावयन्तु प्रावय प्रावयतात् प्रावयतं प्रावयत प्रावयाणि प्रावयाव प्रावयामः लङि अप्रावयत् अप्रावयताम् अप्रावयन् अप्रावयः अप्रावयतम् अप्रावयत अप्रावयम् अप्रावयाव अप्रावयामः विधिनिङि प्रावयेत् प्रावयेतां प्रावयेयुः प्रावयेः प्रावयेतं प्रावयेत प्रावयेयं प्रावयेव प्रावयेम आशिलिङि प्राव्यात् प्राव्यास्तां प्राव्यासुः प्राव्याः प्राव्यास्तं प्राव्यास्त प्राव्यासं प्राव्यास्व प्राव्यास्म लङि लुङि अपुप्रवत् अपुप्रवताम् अपुप्रवन् अपुप्रवः अपुप्रवतम् अपुप्रवत अपुप्रवम् अपुप्रवाव अपुप्रवाम लङि लृङि अप्रावयिष्यत् अप्रावयिष्यताम् अप्रावयिष्यन् अप्रावयिष्यः अप्रावयिष्यतम् अप्रावयिष्यत अप्रावयिष्यम् अप्रावयिष्याव अप्रावयिष्याम इति रूपाणि अत्र भवन्ति अग्रे द्रुधातोः उदाह्रियते द्रावयति विलापयति इत्यर्थः व्याख्याता कथयति द्रावयति इति द्रवत्याज्यं तद्द्रावयति इत्यर्थः धातोर्द्रवीभावार्थकत्वमत्वा आह विलापयति इत्यर्थः नाम द्रवीकरोति इति भावः रूपाणि वदामः तत्र लटि द्रावयति द्रावयतः द्रावयन्ति द्रावयसि द्रावयथः द्रावयथ द्रावयामि द्रावयावः द्रावयामः लिटि तत्रापि क्रीलिटि द्रावयाञ्चकार द्रावयाञ्चक्रतुः द्रावयाञ्चक्रुः द्रावयाञ्चक्रथ द्रावयाञ्चक्रतुः द्रावयाञ्चक्र द्रावयाञ्चकार द्रावयाञ्चक्र द्रावयाञ्चकृव द्रावयाञ्चकृम भूलिटि द्रावयां बभूव द्रावयां बभूवतुः द्रावयां बभूवुः द्रावयां बभूविथ द्रावयां बभूवतुः द्रावयां बभूव द्रावयां बभूव द्रावयां बभूविव द्रावयां बभूविम लुटि द्रावयिता द्रावयितारौ द्रावयितारः द्रावयितासि द्रावयितास्थः द्रावयितास्थः द्रावयितास्मि द्रावयितास्वः द्रावयितास्मः लृटि द्रावयिष्यति द्रावयिष्यतः द्रावयिष्यन्ति द्रावयिष्यसि द्रावयिष्यथः द्रावयिष्यथः द्रावयिष्यामि द्रावयिष्यावः द्रावयिष्यामः लोटि द्रावयतु द्रावयता द्रावयतां द्रावयन्तु द्रावय द्रावयता द्रावयतं द्रावयत द्रावयाणि द्रावयाव द्रावयाम लङि अद्रावयत् अद्रावयताम् अद्रावयन् अद्रावयः अद्रावयतम् अद्रावयत अद्रावयम् अद्रावयाव अद्रावयाम विधिनिङि
द्रावये द्रावयेतां द्रावयेयुः द्रावयेह द्रावयेतं द्रावयेत द्रावयेयं द्रावयेव द्रावयेम आशीर्लिङ्गि द्राव्या द्राव्यास्तां द्राव्यासुः द्राव्याः द्राव्यास्तं द्राव्यास्तद्राव्यासं द्राव्यास्वद्राव्यास्म लुङि अदुद्रवत् अदुद्रवताम् अदुद्रवन् अदुद्रवः अदुद्रवतम् अदुद्रवत अदुद्रवम् अदुद्रवाव अदुद्रवाम ततः अत्र ओः पुयञ्जपरे इति तु न प्रवर्तेत खलु अधिद्रवत् अधिद्रवताम् अधिद्रवन् ओः पवर्ग किम् उक्तं तत्र पवर्ग यक पुयञ्जपरे पवर्ग यणजकारे परे अत्र यण अस्ति खलु कः रेफः तस्मात् परतः अकारः अस्ति वा एवम् अतः अधिद्रवत् अधिद्रवताम् अधिद्रवन् अधिद्रवः अधिद्रवतम् अधिद्रवत अधिद्रवम् अधिद्रवाव अधिद्रवाम् इत्यादीनि स्युः इति चिन्तयामि दोषः कश्चन चेत् भवन्तः परिष्कुर्युः इति प्रार्थये लृङि अद्रावयिष्यत् अद्रावयिष्यताम् अद्रावयिष्यन् अद्रावयिष्यः अद्रावयिष्यतम् अद्रावयिष्यत अद्रावयिष्यम् अद्रावयिष्यम् अद्रावयिष्याव अद्रावयिष्याम ततः अग्रे धातुः अस्ति सूत्रे सृ श्रावयति स्यन्दति इत्यर्थः व्याख्याता वदति स्रवति जलं तत् श्रावयति इत्यर्थः धातोः स्यन्दनार्थकत्वं मत्वा आह स्यन्दति इत्यर्थः एवं खलु रूपाणि वदामः तत्र अस्य रूपाणि तु पूर्वमुक्तानि अस्माभिः तत्र स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीनां वा एवं खलु विकल्पेन इट् तत्र भवति अतः तत्र नैव सः विषयः तु सनि परतः खलु अथवा सन्वद्भावे सति णिचि अपि भवति सत्यं सत्यं तत्र कौमुद्यामतेव सूत्रार्थः उच्यते खलु नाम येषाम् अभ्यासस्य उकारस्य इत्थं वा स्यात् सनि अवर्णे धात्वक्षरे परे असिस्रवत् असुस्रवत् तर्हि तत्र पृ इत्य नाम एषः सृ इति धातुः अपि अस्ति एव खलु अतः असिस्रवत् असुस्रवत् इत्यादीनि रूपाणि पूर्वम् अस्माभिः सुष्ठुतया उक्तानि सन्ति एव पुनः वक्तव्यानि इति नास्ति अस्तु तर्हि प्रकृते अग्रे के विचाराः व्याख्यात्रा क्रियमाणाः सन्ति तत् पश्यामः कथयति प्रीतिं भक्तजनस्य यो जनयते इति आत्मनेपदं तु प्रामादिकमेव नाम एतेन सूत्रेण बुधयुतनशजने पृदृसृभ्योणेः इत्यनेनत्र परस्मैपदविधानमेव भवेत् खलु इति यद्वा भक्तजनः हरौ प्रीतिं जनयति आत्मविषये तां हरिः जनयते इति ण्यन्ताण्णौ रूपं नाम ण्यन्ताण्णौ क्रियते तर्हि प्रथमण्यन्तः लोपे सति अपरस्मात् णिचः अत्र आत्मनेपदविधानं कदाचित् सम्भवेत् इति व्याख्यातुः अभिमतम् अस्य काव्यप्रयोगस्य साधनाय अग्रे गच्छति प्रयोज्यकर्तुः शेषत्वविवक्षया भक्तजनस्येति षष्ठीत्याहुः भक्तजनस्य यो जनयते इत्यत्र षष्ठी प्रकारः उच्यमानः अस्ति तावदेव इति एतावान् विशेषः अत्र सूत्रे भवति इदानीम् अग्रिमं सूत्रं पठामः अग्रे उच्यते निगरण व्याख्यातः निगरण इति इङ्गितं क्रियते मूले पश्यामश्चेत् निगरणचलनार्थेभ्यश्च इत्यस्ति निगरणचलनार्थेभ्यः इति पञ्चम्यन्तं भवति च इति अव्ययपदं भवति निगरणञ्च चलनञ्च निगरणचलने इतरेतरयोगद्वन्द्वः भवति निगरणचलने अर्थौ येषान्ते निगरणचलनार्थाः तेभ्यः निगरणचलनार्थेभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तमिदं भवति
अणेः इत्यपि पञ्चम्यन्तमेव शेषात् कर्तरिपरस्मैपदमित्यतः परस्मैपदमित्यनुवर्तते। अणेः इति तु बुधयुधनषजने पृथुर्भ्यो अणेः इत्यतः अनुवर्तते इति भावः। समीचीनं। पश्यामः किं कथयति व्याख्याता। निगरणं भक्षणं चलनं कम्पनम् एतदर्थकयोः नाम सूत्रार्थं कथयन् अस्ति। एतदर्थकेभ्यः अण्यन्तेभ्यः परस्मैपदमित्यर्थः। कथयति पूर्वसूत्रे प्रूदृसॄणां ग्रहणं तु अचलनार्थानामेव इति। अतएव मूले प्रापयति इत्यादि व्याख्यातं पानमपि भक्षणमेव अपोष्णाति इति श्रुतेः। अतएव न पादं न्याङ्य माङ्य सपरिमुहुरुचिनृतिवतपसः इति सूत्रे पाग्रहणम् अर्थवत्। न पीयतान्नाम चकोरजिह्वया कथञ्चिदेतन् मुखचन्द्रचन्द्रिका इमां किमाचामयसे न चक्षुषी चिरञ्चकोरस्य भवन् मुखस्पृशी इति श्रीहर्षश्लोके अत्र प्रयोगसामर्थ्यम् उच्यमानमस्ति। कथयति श्रीहर्षश्लोके आचामय इति पृथक्पदम् अह विष्णुः आचामय इति पृथक्पदं से इति पृथक्पदम् इति भावः। तत् उपपादयति कथम् अह विष्णुः तस्य स्त्री ईः लक्ष्मीः तया सहिता से इत्येकारान्तस्य से शब्दस्य सम्बोधनम् एङ्घ्रस्वात् इति सम्बुद्धिलोपः इति व्याख्येयम् इति प्रौढमनोरमायां स्थितं। कविप्रयोगस्य अत्र उपपादनं क्रियमाणम् अस्ति। आचामयेः तत्र आचामयसे इति आत्मनेपदं कथं भोः तत्र भक्षणार्थकत्वात् परस्मैपदत्वमेव स्यात् निगरणचलनार्थकेभ्यश्च इत्यनेन इति भावः। अतः कथम् इदं प्रयुक्तम् इति चेत् तत्र परस्मैपदमेव अस्ति भोः आचामय इति पृथक् पदं से इति पृथक् सम्बोधनं पदमिति तस्य प्रयोगस्य साधुत्वम् उपपाद्यमानम् अस्ति इति भावः। अग्रे गच्छति नाम अस्य औचित्यमस्ति वा न वा इति अग्रे उच्चार्यमाणं वर्तते अग्रे प्रतिपाद्यमानमस्ति। वस्तुतस्तु चक्षुषोः मुखचन्द्रिकाकर्मकपानात् मुखचन्द्रिकाकर्मकपानात्मकाचमना असम्भवात् आचामिः आदरे लाक्षणिकः नाम आङ् चमन् धातोः अण्यन्तः अत्र आदरार्थे लाक्षणिकः वर्तते। कथयति अतः निगरणार्थकत्वाभावान् न परस्मैपदत्वम्। अतः निगरणार्थकत्वम् अत्र नास्ति इति कृत्वा परस्मैपदत्वं न भवति। अतः आत्मनेपदत्वं युज्यते खलु। आत्मनेपदप्रत्ययः आचामयसे इति एवं रीत्या क्रियापदे स्वीकारे से इति एकारान्ते क्रियापदे स्वीकारे प्रकृते युज्यते खलु। कथयति न चैवं सति प्रत्यवसानार्थकत्वाभावात् चक्षुषोः गतिबुद्धिति कर्मत्वं न स्यादिति शङ्क्यम्। न चैवं सति प्रत्यवसानार्थकत्वाभावात् चक्षुषोः गतिबुद्धिति कर्मत्वं न स्यात्। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मकाणामणि कर्तासणो कथयति न हि आचामिः अत्र केवले आदरे वर्तते किन्तु पूर्वक आदरे वर्तते। सादरज्ञाने लाक्षणिकति यावत् ततश्च बुद्ध्यर्थकत्वाद् आचामेः चक्षुषोः कर्मत्वं निर्बाधमिति इत्यादि शब्देन्दुशेखरे प्रपञ्चितं। नाम दीक्षितस्य खण्डनमत्र क्षन्तव्यं दीक्षितस्य न। अयं स्वतन्त्रः विचारः व्याख्यायामेव वर्तते। व्याख्यात्रापि शेखरात् अयं विचारः गृहीतः इति तु ज्ञायमानम् अस्त्येव। सम्यक् अस्तु। व्याख्याताग्रे वार्तिकस्य विषये विशेषं कथयन् अस्ति। ततः पूर्वम् अस्माभिः रूपाणि अत्र वक्तव्यानि सन्ति यानि मूले प्रदत्तानि सन्ति। अतः तानि सकृत् वदामः। तत्र निगारयति
दत्तमस्ति खलु कोऽर्थः भक्षयति इत्यर्थः यतः निगरणं भक्षणम् इति खलु उक्तम् अतः कृत्वा अतः रूपाणि वदामः अनन्तात् नाम आत्मनेपदविधानं परस्मैपदविधानमेव अत्र भवति इति भावः तर्हि निगारयति निगारयतः निगारयन्ति निगारयसि निगारयत्थः निगारयथ निगारयामि निगारयावः निगारयामः ततः लिटि तत्रापि क्रीन् लिटि निगारयाञ्चकार निगारयाञ्चक्रतुः निगारयाञ्चक्रुः निगारयाञ्चकर्थ निगारयाञ्चक्रतुः निगारयाञ्चक्र निगारयाञ्चकार निगारयाञ्चक्र निगारयाञ्चकृप निगारयाञ्चकृम भूलिटि निगारयां बभूव निगारयां बभूवतुः निगारयां बभूवुः निगारयां बभूविथ निगारयां बभूवतुः निगारयां बभूव निगारयां बभूव निगारयां बभूविव निगारयां बभूविम असिलिटि निगारयामास निगारयामासतुः निगारयामासुः निगारयामासिथ निगारयामासथुः निगारयामास निगारयामास निगारयामासिव निगारयामासिम लुटि निगारयिता निगारयितारौ निगारयितारः निगारयितासि निगारयितास्थः निगारयितास्थ निगारयितास्मि निगारयितास्वः निगारयितास्मः लृटि निगारयिष्यति निगारयिष्यतः निगारयिष्यन्ति निगारयिष्यसि निगारयिष्यत्थः निगारयिष्यथ निगारयिष्यामि निगारयिष्यावः निगारयिष्यामः नि उपसर्गपूर्वक ऋ निगरण इति धातुः भवति इत्यपि तत्र बुद्धौ स्थापनीयम् अस्तु लुटि निगारयतु निगारयतात् निगारयतां निगारयन्तु निगारय निगारयतात् निगारयतं निगारयत निगारयाणि निगारयाव निगारयाम लङि न्यगारयत् न्यगारयतान् न्यगारयन् न्यगारयः न्यगारयतं न्यगारयत न्यगारयन् न्यगारयाव न्यगारयाम समीचीनं ततः विधिङि निगारयेत् निगारयेतान् निगारयेयुः निगारयेह निगारयेतन् निगारयेत निगारयेयन् निगारयेव निगारयेम आशिलिङि निगार्यात् निगार्यास्तान् निगार्यासुः निगार्याः निगार्यास्तन् निगार्यास्त निगार्यासं निगार्यास्व निगार्यास्म लुङि न्यगारयिष्ट न्यगारयिषातान् न्यगारयिषत न्यगारयिष्ठाः न्यगारयिषाथान् न्यगारयिढ्ढुम् न्यगारयिषि न्यगारयिष्वहि न्यगारयिष्महि लृङि न्यगारयिष्यत् न्यगारयिष्यतान् न्यगारयिष्यन् न्यगारयिष्यः न्यगारयिष्यतन् न्यगारयिष्यत न्यगारयिष्यन् न्यगारयिष्याव न्यगारयिष्याम इमानि रूपाणि भवन्ति निगरणार्थे इतोपि अन्यः धातुः स्वीक्रियमाणः वर्तते अत्र अश इति तत्र अशभोजने क्रियादिस्थः भवति खलु धातुः अतः तस्य आशयति इति एकं रूपम् उच्यमानं वर्तते रूपाणि वदामः आशयति आशयतः आशयन्ति आशयसि आशयथः आशयथ आशयामि आशयावः आशयामः लिटि क्रीन् लिटि आशयाञ्चकार आशयाञ्चक्रतुः आशयाञ्चक्रुः आशयाञ्चकृथ आशयाञ्चक्रतुः आशयाञ्चक्र आशयाञ्चकार आशयाञ्चक्र आशयाञ्चकृव आशयाञ्चकृम भुवि आशयां बभूव आशयां बभूवतुः आशयां बभूवुः आशयां बभूविथ आशयां बभूवथुः आशयां बभूव आशयां बभूव आशयां बभूविव आशयां बभूविम असिरिटि आशयामास आशयामासतुः आशयामासुः आशयामासिथ आशयामासथुः आशयामास आशयामास आशयामासिव आशयामासिम लुटि आशयिता आशयितारौ आशयितारः आशयितासि आशयितास्थः आशयितास्थ आशयितास्मि आशयितास्वः आशयितास्मः ततः लृटि आशयिष्यति आशयिष्यतः आशयिष्यन्ति आशयिष्यसि आशयिष्यथः आशयिष्यथ आशयिष्यामि आशयिष्यावः आशयिष्यामः लोटि आशयतु आशयतात् आशयताम् आशयन्तु आशय आशयतात् आशयतम् आशयत आशयानि आशयाव आशयाम लङि आशयत् आशयताम् आशयन् आशयः आशयतम् आशयत आशयम् आशयाव आशयाम सम्यक् विधिलिङि आशयेत् आशयेताम् आशयेत आशयेताम् आशयेयुः आशयेः आशयेतम् आशयेत आशयेयम् आशयेव आशयेम ततः आशिलिङि आस्यात् आस्यास्ताम् आस्यासुः आस्याः आस्यास्तम् आस्यास्त आस्यासम् आस्यास्व आस्यास्म
ततः लुङि आशिषत् आशिषताम् आशिषन् आशिषः आशिषतम् आशिषत आशिषम् आशिषाव आशिषाम लृङि आशयिष्यत् आशयिष्यताम् आशयिष्यन् आशयिष्यः आशयिष्यतम् आशयिष्यत आशयिष्यम् आशयिष्याव आशयिष्याम। अग्रे भोजयति अस्ति। तानि रूपाणि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठस्तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरूण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते परस्मैपदप्रकरणस्यास्य अस्माकं क्रमे एषः द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।